नाथ महाराज की जय। आज गुरुवार असल्याने रात्री 9:15 वाजता बाबांच्या पालखीची मिरवणूक निघेल। आज गुरुवार होने के कारण रात 9:15 बजे बाबा की पालखी की शोभा यात्रा निकलेगी। आता धूप आरती सुरू होत आहे। सर्वांनी एका सुरात आरती म्हणावी। अब धूप आरती शुरू हो रही है, आप सब एक सुर में आरती गाइए। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। आरती साई बाबा सौख्यदातार जीवा चरण रजातली द्यावा दासा विसावा भक्ता विसावा। आरती साई बाबा जाळूनी आनंद सत्स्वरूपी राहे दंग मुमोक्ष जनादावी निज डोळा श्रीरंग डोळा श्रीरंग। आरती साई बाबा जया मनी जैसा भाव तया दैसा अनुभव दाविसी दया गणा ऐसी तुझी माव तुझी माव। आरती साई बाबा तुमचे नाम ध्याता हरे संसृती व्यथा अगाध तव करणी मार्ग दाविसिया नाथा दाविसिया नाथा। आरती साई बाबा कलियुगी अवतार सगुण परब्रह्म साकार अवतीर्ण झाला स्वामी दत्ता दिगंबर दत्ता दिगंबर। आरती साई बाबा आठा दिवसा गुरुवारी भक्त करी दिवारी प्रभु पद पावया भव भय निवारी भय निवारी। आरती साई बाबा माझा निज द्रव्य देवा तव चरणारज सेवा मागणेची आता तुम्हा देवाधिदेवा देवाधिदेवा। आरती साई बाबा इच्छित दीन चातक निर्मल तोय निज सुख पाजवे माधवाया सांभाळा बोले भाग आपोले भाग। आरती साई बाबा सौख्यदातार जीवा चरण रजातली द्यावा दासा विसावा भक्ता विसावा आरती साई बाबा शिर्डी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर शुद्ध भक्ती चंद्रभागा भाव कुंडली गळाला कुंडली गळाला भाव कुंडली गळाला यावो यावो अवघे जन करू बाबांचे वंदन साईंचे वंदन करू बाबांचे वंदन गणू म्हणे बाबा साई गाव पाव माझे आई पाव माझे आई धाव पाव माझे आई झालेंद्र डांगड वंदीन चरण डोळ्याने पाहिन रूप तुझे प्रेमे अलिंगिन आनंद पूजिन भावे वाळीन म्हणे नाम त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविण त्वमेव त्वमेव सर्वं मम देव देव कायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरि श्रीधरं माधवं गोपिकावल्लभं जानकी नायकं रामचन्द्रं भजे। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। श्री गुरुदेव दत्त अनंता तुला ते कसे रे स्तवावे अनंता तुला ते कसे रे नमावे अनंत मुखांचा शिरे शेष गाथा नमस्कार काष्टा कशी साईनाथा स्मरावे मयि त्वत्पदा नित्यभावे उरावे तरी भक्तीसाठी स्वभावे तरावे जगातारुणी माय दाता नमस्कार साष्टांग श्री साईनाथा वसे जो सदा धावया संत लीला दिसे आज्ञलोका परिजो जनाला परिअंतरी ज्ञान कैवल्य दाता नमस्कार साष्टांग श्री साईनाथा बळाला धला जन्म मानवाचा नरासार्थका साधनी भूत साचा धरू साई प्रेमा गळाया नमस्कार साष्टांग श्री साईनाथा धरावे करी सानाल पद्मबाला धरावे अमाधन्य चुंबो निघाला मुखी घाल प्रेमे धराग्रास आता नमस्कार साष्टांग श्री साईनाथा सुरादी गजांच्या पदावंदिताती शुकादी गजांते समानत्व देती प्रयागादि तीर्थे परिणाम होता नमस्कार साष्टांग श्री साईनाथा तुझ्या ज्या पदा पाहता गोपबाली सदा रंगलेचे स्वरूपे मिळाली शरीरास क्रीडा सरे कृष्णनाथा नमस्कार साष्टांग श्री साईनाथा तुला मागतो मागणे कजावे तरा जोडितो दीन अत्यंत भावे भवी मोहनी राज हातारी हाता। नमस्कार। नमस्कार साष्टांग श्री साईनाथा। ऐसा येवा साई दिगंबरा अक्षय रूपावतारा सर्वै व्यापक तो ज्योतिदारा अनुसया त्रिकुमारा बाबा येवा। काशी स्नान जप प्रतिदिवसे कोल्हापुर भिक्षे श्री निर्मल नदी तुंगा जलप्राशी निद्रा माहुर देशे ऐसा येवा। जोळे लोंबदसे वाम करी त्रिशूल डमरुधारी भक्तावरद सदा सुखकारी देशिल मुक्ती चारी ऐसा येवा। पाये पादुका जपमाला कमंडलो मृगशाला धारण करेवा। नागजटा मुकुट शोभतो माता ऐसा येवा। तत्पर तुझ्या या जय ध्यानी अक्षय ध्यान सदनी लक्ष्मी वास करी विनरजनी रक्षक संकट वारुणी ऐसा येवा। या परिध्यान तुझे गुरुराया दृश्य करी नयनाया पूर्णानंद सुखे काया लाविसे हरे गुण गाया ऐसा येवा। साई दिगंबरा अक्षय रूपावतारा सर्वै व्यापक तो ज्योतिदारा अनुसया त्रिकुमारा बाबा येवा। सदा सत्स्वरूपं चिदानन्दगन्धं जगत्संभवस्थान संहारहेतुं स्वभक्तेच्छयामानुषं दर्शयन्तं नमामीश्वरं सद्गुरु साईनाथं। भवद्वान्दविभवौ समार्ताण्डमीड्यं मनोवादतीतं मुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरु साईनाथं। भवाम्बोधिमग्नार्दितानां जनानां स्वपादाश्रितानां स्वभक्तिप्रियाणां समुद्धारणार्थं करौ सम्भवन्तं नमामीश्वरं सद्गुरु साईनाथं। सदानीं वृक्षस्य मूलाधिवासं सुदस्राविडं दीपमप्यप्रियन्तं तरुकल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या स्वपर्यादिसेवां दृढां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथं। अनेकाश्रुतादर्गलीलाविलासे समाविष्कृतेशानभास्वत्प्रभावम् अहं भावयेनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं साईनाथं। सतां विश्रमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमद्भि जनामोदनं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथं। अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद्दर्शनार्थं पुनीतं प्रभोऽहं नमामीश्वरं सद्गुरुं साईनाथं। श्री साई कृपानिधे गिरणां सर्वार्थसिद्धप्रद युष्मत्पादरज प्रभावमतुलं धातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्रार्पितोऽस्मि प्रभो। श्रीमत्साई परेशपादकमला नान्यच्छरण्यं मम साई रूपधर राघवोत्तमं भक्तकामविबुधद्रुमं प्रभो माययोपहतचित्तशुद्धये चिन्तयाम्यमहर्निशं मुदा शरत्सुधांशो प्रतिमं प्रकाश कृपातपत्रं तव साईनाथ त्वदीयपादाब्जगमाश्रितानां स्वच्छाय याता भवपाकरोतु उपासनादैवत साईनाथ स्तवैर्मयोपासनिनासुतत्वं रमेर्मनोर्मे तव पादयुग्मे भृङ्गो यथाब्जे मकरन्दलुब्धः अनेकजलमार्जितपापसंशयो भवेद्भवत्पादसरोजदर्शनात् क्षमस्व सर्वानपराधपुञ्जकान् प्रसीद साई सद्गुरु दयानिधे श्री साईनाथ चरणामृतपूतचित्तास्तत्पादसेवनरता सततं च भक्त्या संसारजन्यदुरितोद्भवनिर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ति स्तोत्रमेतत्परिवृत्या यो नरस्थं मना सदा सद्गुरु साईनाथस्य कृपापात्रं भवेत् ध्रुवम् ऋषो मम प्रियाम्बिकामसवरी पिता हि ऋषो ऋषो मम प्रियाङ्गना प्रियसुतात्मजा हि ऋषो ऋषो भगिनी बन्धुहि श्वशुरसासुबाई ऋषो दत्त गुरु साई मामसवरी कधी ऋषो कुसो न सुनबाई त्या मजन भ्रातृजाया पुसो पुसो न प्रिय सोय रे प्रिय सगे न ज्ञाती पुसो पुसो सुहृदना सखा स्वजननाप्त बन्धु पुसो हरि न गुरु साई मामसवरी कधी ऋषो कुसो न बला मुले तरुण वृद्धहीना पुसो पुसो न गुरु दाकुटे भजन तोर साने पुसो पुसो न जभले बुरे सुजन साधुहीना पुसो हरि न गुरु साई मामसवरी कधी ऋषो ऋषो चतुरतत्त्ववित् विबुध प्राज्ञ ज्ञानी ऋषो ऋषो हि विदुषी स्त्रिया कुशल पंडिता हि ऋषो ऋषो महिपदीयति भजगतापसी हि ऋषो दत्त गुरु साई मामसवरी कधी ऋषो ऋषो कवि ऋषि मुनि अनघ सिद्ध योगी ऋषो ऋषो हि गृहदेवता निकुलग्रामदेवी ऋषो ऋषो गगविशाच हि मलिन डाकिनी ऋषो दत्त गुरु साई मामसवरी कधी ऋषो ऋषो मृगखगद्रुमि अखिल जीवजन्तु ऋषो ऋषो विटपभ्रस्तरा अचल आपगाब्धि ऋषो ऋषो समवनाग्निवारवनि पञ्चतत्त्वे ऋषो दत्त गुरु साई मामसवरी कधी ऋषो ऋषो विमल किन्नरा अमलयक्षणी ऋषो ऋषो शशिखगादिः। गगनितार काही रुसो रुसो मरराजहि हृदय धर्म राजा रुसो दत्त गुरु साई मामजवरी तदीहि रुसो रुसो मन सरस्वती चपल चित्त तेहि रुसो रुसो वपु दिशा गिला कठिन गाल तोहि रुसो रुसो सकल विश्वहि मयि तो ब्रह्म गोलम रुसो दत्त गुरु साई मामजवरी कधीहि रुसो विमूढ मनुनी हसो मदन मत्सराहीडसो पदाभिरुचि उल्लसो जनन गर्द बीनावसो न दुर्गधृति साधसो अशिव भाव मागे कसो प्रपंच मन हे रुसो दृढ विरक्ति चित्पीडसो गुणाची घृणानसो न च स्पृहा कशाची असो सदैव हृदये वसो मनसि ध्यानि साई वसो परिप्रणय रस निखिल दृश्य बाबादिसो दत्त गुरु साई मा उपरियाचने लारुसो। हरि ओम यज्ञेन यज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्यासन् तेह नागं महिमानसचन्द यत्र पूर्वे साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् काम कामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति सा राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराजमाधिपत्यमयं समन्तपर्याः ईशात् सार्वभौमः सर्वयुषान्नादात् परार्धात् पृथिवी समुद्रपर्यन्ताया एकराळदिरिदप्येष मरुतः परिवेष्टारो मरुतस्यावसंगृहे आवीक्षितस्य कामप्रेर्विश्वे देवा सभासदयति श्रीनारायण वासुदेवाय सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं वेदमवेदं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री प्रभु साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। श्री सच्चिदानंद सद्गुरु। साईनाथ महाराज की जय। हरि ओम। बृहस्पते अतियदर्जो अरेहाद्युमद्विभादिग्रतुमज्जने घु जद्दीदयच्छवसरेत प्रजात तदस्मा सुद्रवीणं धेहि चिद्रं बालार्कप्रभमिन्द्रनीलजटिलं भस्माङ्गरागोज्ज्वलं शान्तं नादविलीनचित्तपवनं शार्दूलजरमाम्बरं ब्रह्मज्ञैः सनकादिभिः परिवृतं सिद्धैः समाराधितं दत्तात्रेयमुपास्महे हृदिमुदां ध्येयं सदा योगिभिः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि। रेताखाड्रेतधामाग्निर्गन्धर्वस्तस्यौखदयोऽप्सरसो मुदो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा। पाट्टाभ्यः स्वाहा। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षतां समर्पयामि। नाभिर्मे चित्तं विज्ञानं वायुर्मे पचितिर्भसद आनन्दनन्दावाण्डौ मे भगः सौभाग्यं वसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि विशिराजा प्रतिष्ठितः। हरिद्रादि सकलसौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि। ऋतुकालोद्भवपुष्पं समर्पयामि। सेवन्तिकावकुलजम्बकपाटलाब्जैः पुन्नागजादिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमालतीभिः स्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भवपुष्पं समर्पयामि। सायङ्काले नैवेद्यः। अन्नपतेन्न।